नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। वनिता यात्रिकाणां सुरक्षार्थं रेल्याने अधिकानां रक्षिपुरुषाणाम् आवश्यकता सन्तीति केरल सर्वकारः रेल मन्त्रालयं प्रति न्यवेदयत्। केरल रेल व्यवस्थायाः सञ्चरतां यात्रिकाणां सुरक्षाविषयेषु रेल्वे रक्षिपुरुषेभ्यः नालिकाशस्त्राणि वोढुम् अनुमतिरपि दातव्यम्। यदि अनुमतिः लभ्यते तर्हि रेल्यानानां तथा रेल यात्रिकाणां च सुरक्षा उपनियन्त्रक SI तल रक्षिपुरुषमेधाविनः नेतृत्वे भविष्यति। रेल्वे रक्षिपुरुषाणां संख्यां वर्धयितुं सर्वकारः आवेदनं कृतवान् अस्ति। वर्तमानकाले रेल्वे सुरक्षा सेना अथवा RPF संघस्य एव संरक्षणाधिकारः। 17,100तमरथ्यायुक्ते केरलराज्ये 13 रक्षिपुरुषकेन्द्राणि वर्तन्ते। रेल्यानानां रेल्यात्रिकानां च संख्याः वर्धितेषु सत्सु नूतन 10 रक्षिपुरुषकेन्द्राणि औट्पोस्ट केन्द्राणि रक्षिपुरुषाणां संख्याः वर्धयितुं च केरल सर्वकारः निवेदनं कृतवान् अस्ति। केरलराज्ये क्षीरस्य मूल्ये वर्धनां कर्तुं चिन्ता अस्ति इति क्षीरविभागमन्त्री जे चिञ्जुराणि प्रस्तौति स्म। तद्देशनिर्वाचनात् परमेव वर्धनीयं करणीयमिति सा प्रास्तौत् च। क्षीरस्य मूल्यवर्धने मिल्मा संघः एव निर्णयं करिष्यतीति सा प्रास्तौत्। क्षीरोत्पादनव्ययः वर्धितसाहचर्ये सति एतत् निर्णयं कर्तुं निश्चितसमितिः सर्वकारं प्रति निर्णयः अदात् इति ज्ञायते। 1 लिटर् मिल्मा क्षीरस्य 5 रूप्यकाणि वर्धयितुमेव निर्देशः। धन्यवादः।